दिव्यमपि कोऽपि संस्कृतं न वदति कथं संस्कृतं वदामि संस्कृतं तु ऋषीणां मुनीनां ब्राह्मणां भाषा अस्ति अतः अहं तु वदामि किमर्थं वदामि अहं संस्कृतं न वदामि अहं संस्कृतं बहु अस्माकं क्षेत्रे वातावरणमेव नास्ति तत् शिक्षकजना अपि नास्ति परममुखमने एव नास्ति अहं किमर्थं पृच्छामि मया कुत्र गतवान् अहं संस्कृतं विद्यालये पठामि शिक्षकः कोऽपि संस्कृतं न पठामि भवन्तः इत्थे गत्वा संस्कृतम् एव वदन्तु कथं वदामि ये न वदन्ति ते न वदन्ति भवन्तः इत्थे गत्वा संस्कृतम् एव वदन्तु अस्तु कथं कथं हरि ओम् हरि ओम् हरि ओम् नमो नमः नमो नमः भवान् कुत्र अस्ति अरे अहं तु अत्र साङ्गानेरमस्ति अत्र शिबिरं चालिष्यति न तत्र भवान् कारावासे अत्र एक शिबिरं चालयतु अस्तु अस्तु अहम् आगच्छामि आगच्छतु अस्तु नमो नमः नमो नमः भवती अपि इच्छति वा मम नाम ईशा मम नाम ईशा मम नाम ईशा भवत्याः नाम किम् मम नाम नेहा मम नाम ईशा भवत्याः नाम किम् मम नाम भगवती मम नाम प्रतिमा भवत्याः नाम किम् मम नाम डम्बुदास भवत्याः नाम किम् मम नाम रुद्रा मम नाम भवत्याः नाम मम नाम किम् भवत्याः नाम ईशा स्वप्नम् अद्यतन अद्य आरभ्य अत्र सम्भाषणशिबिरं चालिष्यति सर्वे जनाः अत्र आगच्छन्तु धन्यवादः पुनः मिलामः जय संस्कृतम् जय